EPG पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। अहं दीपेश विनोद कतीरा श्री सोमनाथ संस्कृत विश्वविद्यालये व्याकरणे सहायक आचार्यरूपेण कार्यं करोमि। पाणिनीयव्याकरणे वैयाकरणसिद्धान्तकौमुदी नामकः ग्रन्थः। तस्य ग्रन्थस्य संज्ञाप्रकरणे वयम् इदानीं द्वितीये पाठे स्मः। प्रथमः पाठः समाप्तः अस्ति, द्वितीये पाठे वयं स्मः। प्रथमे पाठे ग्रन्थकारेण विरचितं मङ्गलाचरणं वयम् अधीतवन्तः। ततः परं प्रत्याहारनिर्माणविधिं ज्ञातवन्तः। तदर्थम् आदिरन्त्येन सहेत तथा च हलन्त्यम् इत्यनयोः द्वयोः सूत्रयोः चर्चामपि वयं तत्र कृतवन्तः। सम्प्रति प्रत्याहारेषु एव कश्चन रप्रत्याहारः वर्तते। एषः अन्येषां प्रत्याहाराणाम् अपेक्षया किञ्चिदिव विलक्षणः। अस्य प्रयोगक्षेत्रमपि सीमितं वर्तते। एतस्य निर्माणविधिः अपि ईषदिव भिन्ना। गतपाठे हकारादिषु अकारः उच्चारणार्थः, लण्सूत्रस्थः अकारः इत्संज्ञकः इति उक्तमासीत्। तत् किमर्थम् उक्तम् इति अस्मिन् पाठे सुस्पष्टं भविष्यति। ततः परं ये स्वराः सन्ति तेषां त्रिविधाः भेदाः भवन्ति। उदात्तादिस्वरकृताः भेदाः भवन्ति, पुनश्च कालकृताः ह्रस्वदीर्घादयः भेदाः भवन्ति, पुनश्च आनुनासिक्यकृताः भेदाः भवन्ति। तान् भेदानपि अस्मिन् पाठे वयं ससूत्रम् अध्येष्यामहे। तत्र आदौ रप्रत्याहारस्य सिद्धये पाणिनिः ग्रन्थकारः उपदेशे अजनुनासिक इत् इति सूत्रं विमृशति। अत्र सूत्रस्य पदच्छेदः भवति उपदेशे अच् अनुनासिकः इत् इति। एवञ्च वृत्तौ लिखति उपदेशे अनुनासिकः अच् इत् संज्ञः स्यात् इति। पाणिनीयव्याकरणे इत् संज्ञाविधायकानि सूत्राणि अष्टाध्याय्याः प्रथमपादस्य तृतीये अध्याये द्वितीयात् सूत्रादारभ्य अष्टमसूत्रपर्यन्तं सन्ति। एतानि 6 सूत्राणि भवन्ति। तेषु प्रथमे पाठे हलन्त्यम् इति एकं सूत्रं वयं पठितवन्तः। तत्र एव हलन्त्यं सूत्रात् पूर्वमेव उपदेशे अजनुनासिक इत् इति सूत्रं भवति। तत्र उपदेशः नाम आद्यानाम् आचार्याणां पाणिनि कात्यायन पतञ्जलीनाम् उक्तयः इत्यपि वयं गते पाठे चिन्तितवन्तः। मुखसहित नासिकया उच्चार्यमाणः वर्णः अनुनासिकः इति उच्यते। लेखने चन्द्रं पुनश्च बिन्दुं कृत्वा वयम् अनुनासिकत्वं दर्शयामः। अच् इति एषः प्रत्याहारः। एवञ्च उपदेशे अच् अनुनासिकः इत् संज्ञां विदधाति एतत् सूत्रम्। अच् प्रत्याहारे अ इ उ ऋ लृ ए ओ ऐ औ एतेषां वर्णानाम् अन्तर्भावः भवति इति अपि वयं पूर्वमेव पठितवन्तः। उपदेशे यः स्वरः अनुनासिकः भवति तस्य इत् संज्ञा कर्तव्या इति एतस्य सूत्रस्य तात्पर्यमस्ति। लण्सूत्रे ल अ ण इति एते 3 वर्णाः सन्ति। तेषु यः अकारः वर्तते सः अच् अस्ति, पुनश्च सः अनुनासिकः अपि अस्ति। अतः प्रकृतसूत्रेण उपदेशे अजनुनासिक इत् इति सूत्रेण तस्य इत् संज्ञा भवति। किन्तु यदि सः अनुनासिकः स्यात् तर्हि एव सः इत् संज्ञकः स्यात्, अन्यथा न स्यात्। लण्सूत्रे अकारस्य तादृशम् अनुनासिकचिह्नाङ्कनं तु न परिलक्ष्यते, तथापि सः अनुनासिकः मन्तव्यः। ततश्च प्रकृतसूत्रेण तस्य इत् संज्ञा करणीया। एषः एव भावः लण्सूत्रे अकारश्च इति वृत्तौ या मूलापङ्क्तिः गते पाठे पठिता तस्य तात्पर्यमासीत्। किन्तु लण्सूत्रे अकारश्च इत्यनेन या इत्संज्ञा उक्ता सा कस्मात् किमर्थं भवति? यद्यपि लण्सूत्रे यः अकारः तस्य अनुनासिकचिह्नाङ्कनं नास्ति, तथापि कथं वयं तस्य इत्संज्ञां कर्तुं शक्नुमः इति आकाङ्क्षायां कौमुदीकारः वदति प्रतिज्ञानुनासिक्याः पाणिनीयाः इति। अस्य कः अर्थः इति चिन्तयामः। तत्र प्रतिज्ञानुनासिक्याः इत्यत्र प्रतिज्ञा आनुनासिक्यं येषां ते
प्रतिज्ञानुनासिक्याः। ते के इति चेत् ते पाणिनिशिष्याः। प्रतिज्ञायते तन्नाम अभ्युपगम्यते, तन्नाम अङ्गीक्रियते, सा प्रतिज्ञा। अनुनासिकस्य भावः आनुनासिक्यं। पाणिनिना प्रोक्तं पाणिनीयं। तद् अधीते जानन्ति वा ते पाणिनिशिष्याः पाणिनीयाः इति शब्देन उच्यन्ते। एवञ्च पाणिनिना स्वयम् अष्टाध्याय्यां नैकत्र वर्णाः अनुनासिकाः उच्चारिताः आसन्। कालक्रमे अष्टाध्याय्याः अनुनासिकचिह्नाङ्कितः पाठः परिभ्रष्टः। सम्प्रति अनुनासिकचिह्नविरहितः एव पाठः समुपलभ्यते। तर्हि अनुनासिकसम्बद्धकार्याणां बोधः कथं भवेत् इति आशङ्कायाम् उच्यते प्रतिज्ञानुनासिक्याः पाणिनीयाः इति। पाणिनीयपरम्परायां ये ग्रन्थाः विरचिताः तेषु विद्यमानेन दिङ्निर्देशेन कार्यानुरोधेन च अनुनासिकत्वसन्दर्भे पाणिनीकृतस्य अष्टाध्यायीपाठस्य अनुमानं कर्तव्यम् इति एतस्याः पङ्क्तेः तात्पर्यम्। एवं लण्सूत्रे यः अकारः अस्ति सः अपि अनुनासिकः मन्तव्यः इति लण्सूत्रे अकारश्च इति दीक्षितवचनस्य तात्पर्यं। फलतः उपदेशे अजन्नासिक इति सूत्रेण तस्य लण्सूत्रस्थ अकारस्य इत्संज्ञा प्राप्नोति। इदानीं लण्सूत्रस्थ अकारस्य इत्संज्ञाकरणे किं फलम् इति मूले उच्यते। लण्सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा। एतेन वाक्येन ग्रन्थकारः रप्रत्याहारं साधयति। आदिरन्त्येन सहेता इति खलु प्रत्याहारनिर्माणविधिवाचकं सूत्रं। तेनैव सूत्रेण इदानीं माहेश्वरसूत्रेषु यत् पञ्चमं सूत्रमस्ति हयवरट् इति, तत्र रेफः वर्तते। एवञ्च तं रेफं वयम् इदानीं निर्मीयमाणे प्रत्याहारे आदिमस्थाने स्थापयामः। ततश्च माहेश्वरसूत्रेषु लण् इति षष्ठे सूत्रे लकारोत्तरवर्ती यः अकारः अस्ति तस्य इदमिदानीम् इत्संज्ञा विहिता। अतः तम् इत्संज्ञकं वयं निर्मीयमाणे प्रत्याहारे द्वितीयस्थाने स्थापयामः। एवञ्च र अ इत्येतद् वर्णद्वयं मिलित्वा र इति एवं प्रत्याहारं साधयतः इत्थं र प्रत्याहारः सिद्धः। अस्मिन् प्रत्याहारे के वर्णाः अन्तर्भवन्ति इति चेत् स्वयं रेफः, एवञ्च रेफ अकारयोः मध्यस्थः लकारः, एवञ्च र प्रत्याहारः रेफ लकारयोः संज्ञा भवति इति सिद्धम्। गतपाठे उक्तमासीत् यत् अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति। अत्र अन्त्यः इत् वर्तते लकारोत्तरवर्ती अकारः, एवञ्च आदिः वर्तते रेफः। मध्यगाः के इति चेत् रेफात् परं विद्यमानः अकारः, पुनश्च तस्मिन् सूत्रे पञ्चमे सूत्रे अन्तिमः वर्णः टकारः, पुनश्च लकारः, पुनश्च इदमिदानीं यस्मै इत्संज्ञा कृता सः अकारः। अकारः अन्तिमः, एवञ्च रेफः आदिमः। मध्ये त्रयः वर्णाः सन्ति। एकः रेफात् परं विद्यमानः अकारः, ततश्च टकारः, पुनश्च लकारः। अतः एतेषां सर्वेषां मध्यगानां संज्ञा किं रप्रत्याहारः भविष्यति इति चेत् न। रेफात् परं विद्यमानः अकारः तु उच्चारणार्थः अस्ति। हकारादिषु अकारः उच्चारणार्थः इति तत्रैव मूले ग्रन्थे दीक्षितेन उक्तम्। इदानीं मध्ये टकारः अपि अस्ति, पुनश्च लकारः अपि अस्ति। तत्र टकारस्य अपि ग्रहणं न कर्तव्यम्। एवञ्च केवलं रेफः लकारश्च अवशिष्टौ। एवं रप्रत्याहारः रेफलकारयोः संज्ञा इति वयं वक्तुं शक्नुमः। किन्तु प्रत्याहारेषु इतां न ग्रहणम् इति उक्तत्वात् अन्तिमस्य लकारोत्तरवर्तिनः अकारस्य तु ग्रहणं न भवति इति स्पष्टं। किन्तु प्रत्याहारेषु मध्ये पतितानामपि इतां ग्रहणं न करणीयम् इति कथं बुध्यते? तत्र उच्यते प्रत्याहारेषु इतां न ग्रहणम् अनुनासिक इत्यादि निर्देशात्। न हि अत्र ककारे परे अच्कार्यं दृश्यते। आदिरन्त्येन सहेता इत्येतत् सूत्रेण कृताः संज्ञाः प्रत्याहारशब्देन व्यवह्रियन्ते इति मूलः पाठः वर्तते। इदानीम् एतस्य चिन्तनं वयं कुर्मः। प्रत्याहारेषु इतां न ग्रहणम् इत्यस्याः पङ्क्तेः एवम् आशयः भवति यत् न केवलं प्रत्याहारेषु अन्तिमस्य इत्संज्ञकस्य वर्णस्य ग्रहणं न कर्तव्यम्,
अपितु प्रत्याहारेषु मध्ये ये संज्ञकाः वर्णाः पतन्ति तेषामपि ग्रहणं न कर्तव्यमिति। एवञ्च अनुनासिकः इति आदिनिर्देशात् इति उच्यते। अनुनासिकसदृशाः नैके शब्दाः अष्टाध्याय्यां स्वयं पाणिनिना पठिताः सन्ति। तेषाम् ईषद् विश्लेषणेन एषः विषयः स्पष्टः भवति। सः कथं स्पष्टः भवति इति वयं पश्यामः। पुनश्च आदिरन्त्येन इति सूत्रेण कृताः संज्ञाः प्रत्याहारशब्देन व्यवह्रियन्ते इति अपि मूले उक्तं। तस्य अर्थः एवं भवति यत् प्रत्याह्रियन्ते शब्दाः अस्मिन् इति प्रत्याहारः। एवम् आदौ एव प्रत्याहारनिर्माणविधिः अस्माभिः अधीतः, तदा आरभ्य वयं प्रत्याहारशब्दस्य प्रयोगं कुर्वन्तः स्मः एव। पूर्वं प्रत्याहारनिर्माणविधौ अस्माभिः ज्ञातं यत् अच् प्रत्याहारे के वर्णाः गृह्यन्ते इति चेत् अ इ उ ऋ लृ ए ओ ऐ औ इति गृह्यन्ते। तत्र णकारस्य ग्रहणं न भवति, पुनश्च ककारस्य ग्रहणं न भवति, पुनश्च ङकारस्य ग्रहणं न भवति, पुनश्च चकारस्य अपि ग्रहणं न भवति। तत् कस्मात् न भवति तद्विषये पाणिनिना किञ्चित् सूत्रं कृतम् अथवा केनापि अन्येन प्रकारेण इदं ज्ञापितम् इति चेत् ज्ञापितं। तत्र अनुनासिकसदृशाः शब्दाः तत्र ज्ञापकाः भवन्ति। अनुनासिकशब्दं वयं पश्यामः। तत्र अनुनासिक इत्यत्र सकारात् परम् इकारः श्रूयते, इकारात् परं ककारः श्रूयते। इदानीं यदि प्रत्याहारेषु मध्ये विद्यमानानाम् इत्संज्ञकानां ग्रहणं भवेत् तर्हि अच् प्रत्याहारे ककारस्यपि ग्रहणं कर्तव्यं भवति। इतः परं शास्त्रे इको यणचि इति किञ्चित् पाणिनीयं सूत्रं विद्यते। यदा अच् परे भवति तदा इकः स्थाने यण् करणीयः इति एतस्य सूत्रस्य तात्पर्यं। तस्मात् ककारे परे पूर्वतनस्य इकारस्य स्थाने यकारः प्राप्नोति। एवं स्थितौ अनुनासिक इत्यत्र सकारोत्तरवर्ती यः इकारः अस्ति तस्य स्थाने यकारं स्थापयित्वा अनुनास्यक इति स्थितिः भवति। तदनन्तरं शास्त्रे लोपोव्योर्वलि इति किञ्चित् अपरं सूत्रं वर्तते। तस्य सूत्रस्य बलेन सकारोत्तरवर्ती यः यकारः अस्ति तस्य लोपः प्राप्नोति। एवञ्च अनुनासिक इति शब्दः न सिद्ध्यति, अपितु अनुनास्क इति शब्दः सिद्ध्यति। किन्तु एतादृशः अनुनास्कशब्दः स्वयं पाणिनिना न प्रयुक्तः। पाणिनिना तु अनुनासिक इति शब्दः प्रयुक्तः। उपदेशे अच् अनुनासिकः इति सूत्रे पाणिनिना अनुनासिकशब्दः पठितः। तस्मात् वयं ज्ञातुं शक्नुमः प्रमाणभूतः खलु पाणिनिः, अतः पाणिनेः व्यचनं व्यर्थं न भवति। एवञ्च स्वयं पाणिनिः एतादृशस्य शब्दस्य प्रयोगेन ज्ञापयति यत् प्रत्याहारेषु मध्ये विद्यमानानाम् इत्संज्ञकानां ग्रहणं न भवति इति। आदिरन्त्येन सहेता इति सूत्रेण कृताः अच् हल् इत्यादि संज्ञाः प्रत्याहाराः उच्यन्ते। शब्देऽस्मिन् प्रति उपसर्गः वर्तते, पुनश्च आ इति उपसर्गः वर्तते, पुनश्च ह्रू धातुः वर्तते। ततश्च ह्रू धातोः घञ् प्रत्ययः क्रियते। घञ् प्रत्ययात् केवलम् अकारः अवशिष्टः भवति। एवञ्च ह्रू इत्यस्य स्थाने हार् इति एतादृशी स्थितिः भवति, तेन प्रत्याहार इति शब्दः सिद्ध्यति। एवञ्च अर्थदृष्ट्या प्रत्याह्रियन्ते तन्नाम संक्षिप्यन्ते वर्णाः अस्मिन् इति प्रत्याहारः इत्येतादृशः वर्णानां संक्षेपेण निर्देशार्थं प्रत्याहारशब्दः प्रयुज्यते। माहेश्वरसूत्राणाम् आधारेण नैके प्रत्याहाराः निर्मातुं शक्यन्ते। पाणिनीयव्याकरणपरम्परायां तावत् आहत्य 44 प्रत्याहाराः प्रयुक्ताः सन्ति। तेषु 42 प्रत्याहाराः स्वयं पाणिनिना अष्टाध्याय्यां प्रयुक्ताः सन्ति। ततश्च भिन्नः यम् इति प्रत्याहारः उणादिसूत्रेषु वर्तते। एवञ्च चय प्रत्याहारः वार्तिककारेण वररुचिना प्रयुक्तः अस्ति। आहत्य 44 प्रत्याहाराणाम् अस्माकं पाणिनीयव्याकरणे प्रयोगः अस्ति। माहेश्वरसूत्र बलेन निर्मितानां 44 प्रत्याहाराणां प्रयोगः वर्तते। इत्थं र प्रत्याहारः अस्माभिः चिन्तितः। र प्रत्याहारस्य प्रयोगः कुत्र इति तु किञ्चित् अग्रे वयं प्रतिपादयिष्यामः। सम्प्रति स्वराणां चिन्तनं कुर्मः। वर्णानाम् उच्चारणस्थान प्रकारादिकं प्रातिशाख्येषु
शिक्षाग्रन्थेषु च विस्तरेण चर्चितं वर्तते। काश्चन व्याकरणप्रक्रियाः वर्णाश्रिताः सन्ति, अतः व्याकरणशास्त्रस्य आरम्भे वर्णानां भेदाः, उच्चारणस्थानानि, प्रयत्नाः च ज्ञातव्याः भवन्ति। सर्वेपि सामान्याः मनुष्याः वाग्यन्त्रस्य, जिह्वायाः जम्भस्य, एषः जम्भः भवति, पुनः मुखविवरस्य, नासिकाविवरस्य च प्रयोगेन असङ्ख्यान् ध्वनीन् उत्पादयितुं शक्नुवन्ति। तेषु येषां ध्वनीनाम् उपयोगः संस्कृतभाषायां भवति ते अत्र वर्णाः इति शब्देन उच्यन्ते। पाणिनीयशिक्षायाम् उक्तं त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवा इति। तथा हि संस्कृते प्रयुक्तानां ध्वनीनां तन्नाम वर्णानां संख्या 63 वा 64 वा इति मन्यते। तत्रैव पुनः उच्यते स्वराः 21 स्पर्शाणां 25 इत्यादिकम्। एवञ्च स्वरशब्दः अत्र अ इ उ इत्यादीनां वर्णानां कृते प्रयुक्तः। व्याकरणशास्त्रे इमे स्वराः अच् प्रत्याहारे अन्तर्भवन्ति इति तु आदौ एव उक्तं। स्वरेतराः वर्णाः व्यञ्जनानि इति उच्यन्ते। व्याकरणशास्त्रे एतेषाम् अन्तर्भावः हल् प्रत्याहारे भवति। प्रत्येकं स्वरस्य स्वतन्त्रम् उच्चारणं सुकरं। प्रायः व्यञ्जनानां तादृशं स्वतन्त्रम् उच्चारणं दुष्करं, दुर्ग्राह्यञ्च भवति। व्यञ्जनानां स्पष्टप्रतिपत्तये उच्चारणसुखार्थञ्च प्रायः व्यञ्जनादौ व्यञ्जनान्ते वा कस्यचित् स्वरस्य उच्चारणं क्रियते। व्याकरणमहाभाष्यनामके ग्रन्थे उक्तं न पुनः अन्तरेण अचां व्यञ्जनस्य उच्चारणम् अपि भवति। स्वयं राजन्ते स्वराः अन्वग्भवन्ति व्यञ्जनानि इति। व्याकरणशास्त्रे अच् प्रत्याहारे सर्वे स्वराः अन्तर्भवन्ति इति आदौ उक्तम्। अच् प्रत्याहारे अ इ उ ऋ लृ ए ओ ऐ औ च एते स्वराः अन्तर्भवन्ति। सर्वेषामपि एतेषां त्रिविधाः भेदाः भवन्ति। तद्यथा कालकृताः भेदाः, उदात्तादिस्वरकृताः भेदाः, अनुनासिक्यकृताः भेदाः च। सर्वानपि एतान् क्रमशः द्रक्ष्यामः। तत्र कालकृतभेदानां ज्ञापनार्थं ग्रन्थकारः सूत्रं प्रस्तौति ऊकालोज्झ्रस्वदीर्घप्लुतः इति। एतत् सूत्रम् अष्टाध्याय्याः प्रथमाध्यायस्य द्वितीयपादस्य 27तमं सूत्रम्। अत्र पदच्छेदः भवति ऊकालः अच् ह्रस्व दीर्घ प्लुतः इति। एवञ्च ऊकालः अच् क्रमशः ह्रस्व दीर्घ प्लुत संज्ञाः प्राप्नोति। तत्र वृत्तौ उक्तम् उश्च ऊश्च ऊश्च वः। वामकालः इव कालो यस्य सोच् क्रमाद् ह्रस्वदीर्घप्लुतसंज्ञा स्यात् स प्रत्येकम् उदात्तादिभेदेन त्रिधा इति। तन्नाम उः ऊ ऊ एते मिलित्वा वः भवन्ति। यथा गुरुशब्दः बहुवचने गुरवः इति भवति, अथवा वधूशब्दः वध्वः इति भवति। तद्वत् उश्च ऊश्च ऊश्च वः। एवञ्च वामकालः नाम एतेषां त्रयाणाम् उकाराणां कालः इव कालः, तत्सदृशः कालः यस्य सः अच् नाम ते स्वराः क्रमात् ह्रस्वदीर्घप्लुतसंज्ञां प्राप्नुवन्ति। अत्र उः च ऊ च ऊ च वः इत्यत्र इतरेतरद्वन्द्वसमासः वर्तते। बहुत्र इतरेतरद्वन्द्वसमासः प्रयुज्यते रामलक्ष्मणौ इत्यादिषु स्थानेषु, तद्वदत्रापि कृतम्। एवञ्च समासे सन्धिः अनिवार्यः भवति। अत्र सवर्णदीर्घसन्धिः क्रियते। सवर्णदीर्घसन्धिनियमानुसारं ह्रस्वस्य दीर्घश्च पुनश्च प्लुतस्य उकारस्य स्थाने दीर्घ उकारः प्राप्नोति। तदेव वः इत्येतेषाम् इत्यस्मिन् अर्थे वाम् इति शब्दः प्रयुक्तः। दीर्घ उकारस्य षष्ठीबहुवचनान्तं रूपं वाम् इति भवति। एवञ्च वामकालः नाम त्रिविधानाम् उकाराणां कालः ऊकालः इति शब्देन उच्यते। किन्तु अत्र उकालः अच् इति उक्तं। मूले सूत्रे ऊकालः अच् इति उक्तं। ऊकालः अच् इत्यस्य वामकालः इव कालः यस्य सः अच् इति एवं समासः कर्तव्यः भवति। एतादृशाः समासाः अपि नैके लोके प्रसिद्धाः। यथा गजाननः इति शब्दः, आननं नाम मुखं। गजाननः इत्यस्य अर्थः भवति गजस्य आननम् इव आननं यस्य सः गजाननः। तद्वत् वामकालः इव कालः यस्य सः
ऊकालः। तर्हि वामकालः इवकालः कस्य भवति इति चेत् अनुक्षणम् उक्तम् अच् ऊकालोच् इत्यत्र वामकालः इवकालः कस्य भवति इत्यत्र उक्तं वामकालः इवकालः अचः भवति, नाम सर्वेषां स्वराणां भवति। तर्हि तेषु ये ह्रस्वाः भवन्ति तेषां ह्रस्वसंज्ञा, दीर्घाः भवन्ति तेषां दीर्घसंज्ञा, प्लुताः भवन्ति तेषां प्लुतसंज्ञा। ह्रस्वाः नाम एकमात्रात्मकः उच्चारणकालः येषां भवति ते ह्रस्वाः इति उच्यन्ते। द्विमात्रात्मकः उच्चारणकालः येषां भवति ते दीर्घाः इति उच्यन्ते। पुनश्च त्रिमात्रात्मकः उच्चारणकालः येषां भवति ते प्लुताः इति उच्यन्ते। किञ्चित् चिन्तयामश्चेत् ज्ञायते यत् इकारे ईकारे च, नाम ह्रस्वे दीर्घे च इकारे उच्चारणपद्धतौ कोऽपि भेदः नास्ति, किन्तु उच्चारणकाले एव भेदः अस्ति। ह्रस्वस्य इकारस्य उच्चारणकालः एकमात्रात्मकः, दीर्घस्य इकारस्य उच्चारणकालः द्विमात्रात्मकः। तथैव प्लुतस्य अपि प्रयोगः संस्कृते भवति। प्लुतस्य ईकारस्य उच्चारणकालः त्रिमात्रात्मकः। पाणिनीयशिक्षा नामके ग्रन्थे उक्तं चाशस्तु वदते मात्रां द्विमात्रञ्चैव वायसः शिखिरौति त्रिमात्रन्तु नकुलस्तु अर्धमात्रकम् इति। एतेषां विभिन्नानां प्राणिनां शब्दम् आकलय्य ततः मात्राकालं ज्ञापयितुमत्र प्रयत्नं कृतवन्तः सन्ति। इदानीम् ऊकालः अच् ह्रस्वदीर्घप्लुतः इत्यस्य स्थाने यदि ईकालः अच् ह्रस्वदीर्घप्लुतः इति सूत्रं यदि अभविष्यत्, अथवा आकालो ह्रस्वदीर्घप्लुतः इति सूत्रं यदि अभविष्यत्, तर्हि तदपि दोषाय न अभविष्यत्। किन्तु प्रकृतौ वयं पश्यामः कुक्कुटस्य रवः भवति। कुक्कुटस्य रवे त्रिविधः अपि उकारः श्रूयते। प्रकृतसूत्रे तस्यैव कुक्कुटरवस्य अनुकरणाय अत्र उकारः प्रयुक्तः इति व्याख्याकारः स्पष्टीकुर्वन्ति। एवं ह्रस्वदीर्घप्लुतसंज्ञाः प्राप्ताः सर्वैः स्वरैः एतेन सूत्रेण। इदानीम् उदात्तादि स्वरभेदाः उच्यन्ते। तत्र उच्चैरुदात्तः इति एकं सूत्रं प्रस्तुतम्। उच्चैः उदात्तः इत्येवं तस्य पदच्छेदः। एतदपि संज्ञासूत्रम्। अत्र अनुवृत्त्या अच् इति पदं लभ्यते। एवञ्च उच्चैः उच्चार्यमाणः अच् उदात्तः भवति इति ज्ञायते। तालु आदिषु सभागेषु स्थानेषु ऊर्ध्वभागे निष्पन्नः अच् उदात्तसंज्ञः स्यात् इति मूले उक्तं। पुनश्च उदाहृतम् आये इति। तत्र आये मित्रा वरुणा इत्यादि मन्त्रः वर्तते वेदेषु, सः उदाहरणरूपेण तत्र प्रस्तुतः। अत्र उच्चैः इत्यस्य ऊर्ध्वभागे इति अर्थः कर्तव्यः। मुखविवरे जिह्वायाः गमनेन, उच्चैर्गमनेन यतः उच्चारणं भवति तानि कण्ठ, तालु इत्यादीनि स्थानानि भवन्ति। एतानि स्थानानि सभागानि, नाम तत्र भागाः सन्ति। तेषु उच्चारणस्थानेषु ऊर्ध्वभागः कश्चन अस्ति, अधोभागः कश्चन अस्ति इत्येवं विभागः कल्पयितुं शक्यः। तत्र ऊर्ध्वभागे यः स्वरः निष्पन्नः भवति तस्य उदात्तसंज्ञा भवति इति सूत्रस्य तात्पर्यं। तत्र उदाहरणम् आये मित्रा वरुणा इति प्रस्तुवन्ति। ततश्च ग्रन्थकारः अग्रिमं सूत्रं प्रस्तौति नीचैरनुदात्तः इति। नीचैः अनुदात्तः एतत् सूत्रम् अनुदात्तसंज्ञां करोति। अत्रापि अच् शब्दस्य अनुवृत्तिः प्राप्यते। एवञ्च नीचैः उच्चार्यमाणः अच् अनुदात्तः स्यात्। पुनश्च ताल्वादयः, ताल्वादीनि स्थानानि सभागानि, तत्र अधोभागः नीचैः इत्यनेन अधोभागः ग्रहीतव्यः। अधोभागात् उच्चार्यमाणः अच् अनुदात्तसंज्ञः स्यात् इति एतस्य अर्थः भवति। तत्र अर्वाग् यज्ञसङ्क्राम इति उदाहरणं मन्त्रेण दत्तम्। अनुदात्तस्य लेखनवेलायां वर्णस्य अधः अधोरेखाङ्कनं क्रियते। तेन सः वर्णः अनुदात्तः उच्चारणीयः अस्ति इति अस्माभिः ज्ञायते। ततश्च समाहारः स्वरितः इति सूत्रं प्रस्तूयते। इदमपि संज्ञासूत्रम्। एवञ्च उदात्त अनुदात्तत्वे वर्णधर्मौ समाह्रियेते यस्मिन् सः अच् स्वरितसंज्ञः स्यात् इति वृत्तिः वर्तते। अस्य सूत्रस्य अर्थकरणसमये महाभाष्यस्य प्रामाण्यात् अनुवृत्त्या प्राप्तयोः
उपरि सूत्रद्वयं वर्तते, उच्चैरुदात्तः नीचैरनुदात्तः इति। उभयोः अपि सूत्रयोः उदात्त अनुदात्तशब्दौ प्राप्यते। एतयोः द्वयोः अपि उदात्तानुदात्तशब्दयोः षष्ठ्यन्ततया विभक्तिपरिवर्तनं करणीयं भवति। ततः एतौ शब्दौ संज्ञे स्तः इति न मन्तव्यं, प्रत्युत एतौ धर्मपरकौ मन्तव्यौ। नाम उदात्तशब्दः उदात्तत्वधर्मबोधकः, अनुदात्तशब्दः अनुदात्तत्वधर्मबोधकः इत्येवं मन्तव्यं। समाहारः नाम एकत्र आनयनं। तेन उदात्तत्वस्य अनुदात्तत्वस्य च एकत्र आनयनं यस्मिन् स्वरे भवति सः स्वरितसंज्ञः भवति इति अर्थः लभ्यते। उदात्तत्वं च अनुदात्तत्वं च यदा एकस्मिन् स्वरे एकत्र आनीयते तदा वर्णस्य कस्मिन् भागे उदात्तत्वं स्यात्, कस्मिन् भागे च अनुदात्तत्वं स्यात् इति जिज्ञासा भवति। तदानीम् अग्रिमं सूत्रं प्रस्तौति, तस्य आदितः उदात्तम् अर्धह्रस्वम्। सूत्रमस्ति तस्यादित उदात्तम् अर्धह्रस्वम्। इदमपि संज्ञासूत्रं। तस्य नाम स्वरितसंज्ञकस्य वर्णस्य आदितः अर्धम् अर्धह्रस्वम् उदात्तं शेषम् अनुदात्तम् इति एवम्। अत्र वृत्तौ उच्यते ह्रस्वग्रहणम् अतन्त्रम्। स्वरितस्य आदितः अर्धम् उदात्तं बोध्यम्, उत्तरार्धं तु परिशेषात् अनुदात्तम्। स्वरितसंज्ञके वर्णे उदात्तत्व अनुदात्तत्वयोः समाहारः भवति इति आदौ उक्तम्। सम्प्रति तस्य समाहारस्य स्वरूपम् उच्यते। यः स्वरितः भवति तस्य अर्धह्रस्वं, तन्नाम ह्रस्वस्य अर्धम्, अर्धह्रस्वम् इत्यस्य अर्थः भवति ह्रस्वस्य अर्धम् उदात्तं भवति इति। तेन ह्रस्वस्य अवशिष्टम् अर्धम् अनुदात्तं भवति इति अर्थः स्वयमेव प्राप्यते। अत्र एका समस्या भवति, ह्रस्वस्वरे एव स्वरितव्यवस्था उक्ता भवति, किन्तु वेदेषु वयं पश्यामः दीर्घाः प्लुताः अपि स्वराः स्वरिताः दृश्यन्ते। तस्मात् ग्रन्थकारः कथयति ह्रस्वग्रहणम् अतन्त्रम् इति। अत्र तन्त्रशब्दः प्रधानार्थे वर्तते। एवञ्च अतन्त्रं नाम अप्रधानं, तन्नाम अविवक्षितार्थकम् इति। तेन तस्य आदितः उदात्तमर्धम् इत्येव सूत्रं पर्याप्स्यति इति भावः। तात्पर्यं ह्रस्वस्वरितस्वरे आद्या अर्धमात्रा उदात्ता उच्चारणीया, अवशिष्टा तु अनुदात्ता। दीर्घस्वरितस्वरे आद्या अर्धमात्रा उदात्ता उच्चारणीया, अवशिष्टा सार्धैकमात्रा अनुदात्ता। प्लुतस्वरितस्वरे आद्या अर्धमात्रा उदात्ता उच्चारणीया, अवशिष्टे सार्धद्विमात्रे अनुदात्ते कर्तव्ये इति। एवं मूले तस्य च उदात्तस्वरितपरत्वे श्रवणं स्पष्टम्, अन्यत्र तु उदात्तश्रुतिः प्रातिशाख्ये प्रसिद्धा। पुनश्च क्व वो अश्वाः रथानां ये अराः शतचक्रं यो ह्यः इत्यादिषु अनुदात्तः, अग्निमीडे इत्यादिषु उदात्तश्रुतिः इति उक्तं। तन्नाम स्वरितस्वरस्य आदिमः अर्धमात्राभागः उदात्तः श्रूयते इति आदौ यत् कथितम्, अवशिष्टः अर्धभागः अनुदात्तः भवति इति, किन्तु सः भागः सूत्रे नोक्तः। यतः अवशिष्टे भागे अनुदात्तस्वरः स्पष्टतया तदा एव श्रूयते यदा तदनन्तरं कश्चन उदात्तः स्वरितः वा स्वरः भवति। एवञ्च एतस्य विषयस्य नैकानि उदाहरणानि ग्रन्थे उक्तानि। तदनन्तरं मूले उक्तं यत् सः नवविधः अपि प्रत्येकम् अनुनासिक अननुनासिकभेदाभ्यां द्विधा। एवञ्च मुखनासिकावचनः अनुनासिकः भवति इति उक्तं। तेन श्वासनलिकातः यः श्वासः वहति सः यदा मुखविवरेण सह नासिकाविवरादपि वहति तदानीं यद् उच्चारणं श्रूयते तद् अनुनासिकम् उच्चारणम् इति उच्यते। एवञ्च वृत्तौ उक्तं यत् अनेन प्रकारेण अ इ उ ऋ वर्णानाम् 18 भेदाः भवन्ति। तत्र 3 कालकृताः भेदाः, 3 स्वरकृताः भेदाः, एवञ्च 2 आनुनासिक्यकृतौ भेदौ भवतः। एवम् अस्मिन् पाठे अस्माभिः र-प्रत्याहारः साधितः। पुनश्च र-प्रत्याहारसाधनानन्तरं ये स्वराः भवन्ति तेषां त्रिविधाः भेदाः दृष्टाः। तत्र स्वरकृताः भेदाः, कालकृताः भेदाः, एवञ्च आनुनासिक्यकृताः भेदाः अन्तर्भवन्ति। एवञ्च अकारादीनां वर्णानाम् आहत्य 18 भेदाः भवन्ति इति अस्माभिः अस्मिन् पाठे प्रतिपादितं। धन्यवादः।